नमस्काराः। स्वागतं भवतां सर्वेषाम्। इदं संसत् टीवी। सम्प्रति संस्कृतस्य प्रवर्धनाय संकल्पितानां जनानाम् अहर्निशं प्रयत्नं पश्यन्तां प्रस्तोता डॉक्टर प्रसूनः। संस्कृते वार्तालापं भवति। संसत् टीवी इत्यां संस्कृते कार्यक्रमः आगच्छति। जनाः रैली इत्यादि संवर्गम् आह्वयन्ति च। संस्कृत भाषायाम् उच्चैः भाषणादि कुर्वन्ति। संस्कृत दिवसः, संस्कृत सप्ताहश्च इत्यादि अपि आयोजयन्ति। एतत् सर्वं कथम् अभवत्? वस्तुतः अहर्निशं जागरणं कृत्वा अथक परिश्रमेण शक्तमेतत्। शृण्वन्तु सर्वे। विश्व संस्कृत दिवसेषु अस्माकं प्रधानमन्त्रिणः बहुवारं संस्कृतस्य प्रति सर्वान् आग्रहपूर्वकम् उक्तवन्तः। स्वयं कानिचन वाक्यानि अपि संस्कृते उक्तवन्तः। सावन मास की पूर्णिमा इस तिथि को विश्व संस्कृत दिवस मनाया जाता है। सर्वेभ्यः विश्व संस्कृत दिवसस्य हार्दिक शुभकामनाः। आप सभी को विश्व संस्कृत दिवस की बहुत बहुत बधाई। हम सब जानते हैं कि संस्कृत दुनिया की सबसे प्राचीन भाषाओं में से एक है। इसे कई आधुनिक भाषाओं की जननी भी कहा जाता है। संस्कृत अपनी प्राचीनता के साथ साथ अपनी वैज्ञानिकता और व्याकरण के लिए भी जानी जाती है। भारत का कितना ही प्राचीन ज्ञान हजारों वर्षों तक संस्कृत भाषा में ही संरक्षित किया गया है। योग, आयुर्वेद और फिलॉसफी जैसे विषयों पर रिसर्च करने वाले लोग अब ज्यादा से ज्यादा संस्कृत सीख रहे हैं। कई संस्थान भी इस दिशा में बहुत अच्छा काम कर रहे हैं। तत्तु प्रधानमन्त्रिणः उक्तवन्तः। किन्तु अद्य अत्र एकेन बालकेन सह अहं मेलयामि भवतः। किन्तु ततः पूर्वं सर्वेषाम् अभिनन्दनं कुर्वन्ति जनाः, सार्धं मन्त्रेण च गीतेन च। बालः सर्वे श्रीरामः हृदपि च चन्दनमस्मिन् देशे ग्रामो ग्रामः सिद्धवनम् यत्र च बाला देवी स्वरूपा बालः सर्वे श्रीरामः बालः सर्वे श्रीरामः। अस्तु, बालकः एकः यत् अहम् उक्तवान् आसम्, एषः बालकः हिन्दीम् अपि सम्यक् वक्तुं न जानाति, किन्तु संस्कृतं वक्तुं शक्नोति सः। एषः संस्कृतगीतमपि बहु सम्यक् गायति। पश्यन्तु, शृण्वन्तु एकवारम् एतस्य पूर्णगीतं च स्वरं च। सूरा वयं धीरा वयं वीरा वयं सुतरां गुणशालिनो बलशालिनो जयगामिनो नितरां। सूरा वयं धीरा वयं वीरा वयं सुतरां ध्रियमानसा गतलालसा प्रियसाहसा सततं जनसेवका अतिभावुका शुभचिन्तका नियतं। सूरा वयं धीरा वयं वीरा वयं सुतरां धनकामना सुखवासना नसवासना हृदये ऊर्जा स्वला बर्ज्वा स्वला
अति निचला विजये शूरा वयं धीरा वयं वीरा वयं सुतराम्। देल्ही स्थित सेवाधाम विद्यालयः संस्कृत भारत्याः प्रकल्पः संवादशाला एवं बद्री भगत वेद विद्यालयः अर्थात संस्थान त्रयाणां संयुक्त तत्वावधाने आयोजिते कार्यक्रमे बालकस्य प्रतिभा दृष्टा। सौभाग्यं वर्तते वयं संस्कृत सप्ताह दिवसे अत्र सभागारे समुपस्थिताः स्मः। मंचे विराजमानाः अतिथयः तथा च सम्मुखे छात्राः प्रबन्धकाश्च समुपस्थिताः सन्ति। तेषाम् अहम् अस्मिन् कार्यक्रमे समेषां स्वागतं करोमि। भवतु भारतम् इति गीतं नृत्येन सह प्रस्तुयन्ते छात्राः। श्री सरस्वत्यै नमः। श्री वेदपुरुषाय नमः। हरिः ॐ। भद्रं कर्णेभिः शृणुयामा देवा भद्रं पश्येमाक्षाभिर्जाजत्राः। धारा प्रवाह 14 दिन में धारा प्रवाह संस्कृत कैसे बोलें, इसका प्रत्यक्ष उदाहरण संवादशाला है। आप संवादशाला वह एक दैवी वाक स्थान है जहां आप रह करके 14 दिन के आभ्यंतर संस्कृत सीख सकते हैं। द्वितीयं बद्री भगत वेद विद्यालयः सप्तवर्षात्मकं तत्र कश्चन पाठ्यक्रमः अस्ति। शुक्ल यजुर्वेद माध्यान्दिनी शाखायाः 7 साल में समग्र वेद कंठस्थ कराया जाता है। आप वहां आकर के प्रत्यक्ष देख सकते हैं। सर्वेपि बटुकाः 7 वर्षेषु कंठस्थीकृताः वेदाः सन्ति। तृतीयम् अस्माकं सेवाधाम विद्यालयः। इदानीम् अस्माकं विमल महोदयाः प्राचार्याः मित्रसदृशाः एव सन्ति। ते माम् उक्तवन्तः सेवाधाम विद्यालये अहं ज्ञापयामि। IIT दिल्ली IIT से यहाँ टीचर आते हैं और यहाँ आकर के स्टूडेंट्स को विशेष प्रशिक्षण देते हैं। इदानीम् अहं श्यामसुन्दर महोदयं मंचे आह्वयामि। स आगत्य अस्मान् उद्बोधयिष्यति इति निवेदनं करोमि। मया किम् उक्तम् आदौ वन्दे संस्कृतमातरं। किमर्थम् उक्तं? किं वा संस्कृतं मातृपदम् आरूढते वा न वा? माता किं करोति? अस्माकं भोजनेन अस्माकं शरीरं पुष्णाति। तथैव संस्कृतमपि आयुर्वेदमाध्यमेन अस्माकं शरीरं पुष्णाति। माता किं करोति? माता अस्माकं मानसनिर्माणं करोति। दृढसङ्कल्पवान् मे पुत्रो भवतु इति साधयति। तथैव संस्कृतमपि योगमाध्यमेन अस्माकं सुदृढमनः स्थापयति। इतोपि माता किं करोति? समाजे किं करणीयं किं न करणीयम् इत्यपि शिक्षयति। तथैव संस्कृतम् अपि धर्मशास्त्रमाध्यमेन स्मृतिग्रन्थमाध्यमेन समाजे किं करणीयं किं प्रशंसनीयं कार्यं किञ्च दण्डनीयं कार्यम् इत्यपि विभेदयति। परम् इदानीं प्रायः अस्माकं समाजे अस्माकं परिजनानां गृहेपि प्रायः संस्कृतस्य अध्ययनाध्यापनं प्रायः समापनं भवति। अतएव सर्वैः एव गृहे गृहे गत्वा बालान्
संस्कृत प्रशिक्षणाय प्रेरयन्तु, येन प्रायः प्रत्येक कॉलोनी मध्ये अथवा प्रत्येक ग्रामे संस्कृत प्रशिक्षण शिबिराणि भवेयुः, येन बालानां संस्कृतज्ञानं भवेत्। यत् संस्कृतज्ञानेन विना हिंदी भाषायाः अपि सम्यक् ज्ञानं न भवति। प्रायः हिंदी भाषायामपि जनाः उच्चारणमपि सम्यक् न कुर्वन्ति, तत् संस्कृत श्लोकानाम् उच्चारणं कथं भविष्यति। अतएव प्रायः यत्र सर्वत्र स्वसमीपे स्वगृहेपि यदि भवेत् चेत् छात्रान् प्रेरयतु। ये छात्राः षष्ठी कक्षायां, सप्तमी अष्टमी कक्षायां, प्राइमरी कक्षायाम् अपि भवन्ति, तेषामपि गृहे गृहे एतत् प्रशिक्षण शिबिराणि न भवेत्, परं गृहे गृहे यदा पूर्वं गुरुकुले गुरुगृहे एव संस्कृत वेदस्य अध्ययनं भवति स्म, तावत् अस्माकं सर्वेषामपि दायित्वम् अस्ति। तत्र अन्यान्याः संस्कृतकार्यक्रमाः अपि अभवन्। बालकाः संस्कृते विभिन्नविषयं स्वीकृत्य नाटकादि कुर्वन्ति स्म। अहो, संस्कृते नैव सर्वं। प्राचीनतम एवं आधुनिकतम विषयवस्तु मेलनं पश्यन्तु सर्वे। आधुनिककाले चलनचित्रण संचयने कीदृशं कार्य संस्कृते भवति, तत् एकं व्यङ्ग्यरूपेण संस्कृतेनैव प्रस्तुतं कृतम्। हेलो, हरि ओम। का वदति? अहं महेश भट्ट। किं? संस्कृतफिल्म निर्माणं न, किन्तु मम समीपे अभिनेता नास्ति। अहम् अभिनयं करोमि। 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 वदामि मम नाम रंजित अस्ति। वदामि मम नाम राहुल अस्ति। वदामि मम नाम संदीप अस्ति। वदामि मम नाम मयंक अस्ति। वदामि मम नाम किशोर अस्ति। वदामि मम नाम सत्यवान अस्ति। अस्तु, एकं नाटकं। रोल कैमरा एक्शन। पीड़ा भवति, पीड़ा भवति, पीड़ा भवति। उदरे पीड़ा भवति, उदरे पीड़ा भवति। वेदे समीपे चलति। पीड़ा भवति, पीड़ा भवति, पीड़ा भवति। वेदे समीपे चलति। कट। एवं नाचते किंचित् करुणरस आवश्यकम्। एकं नाटकं पुनः प्रस्तुतम्। एतत् नाटकं चाणक्य जीवने आधारितम् अस्ति। वस्तुतः एषा लघुनाटिका अस्ति, किन्तु सन्देशः तु महत्त्वपूर्णमेव। कार्यक्रमस्य अवलोकनं कुर्वन्ति चेत् शिक्षकानां महत्त्वः कः, कथं शिक्षकाः विश्वस्य दिग्दर्शनं कुर्वन्ति। पाटलिपुत्रे राजा धनानन्दस्य सभायां चाणक्यः निर्भीकरूपेण उक्तवान् यत् अहं शिक्षकः अस्मि। प्रलयं च निर्माणं च मम सदृशस्य आचार्यस्य अङ्के एव क्रीडति। आवश्यकता भवति चेत् भवतः सदृशं सम्राटस्य निर्माणमपि करिष्यामि। हो राजन्, ब्रह्मतत्त्वज्ञान ब्राह्मणान् मा अवमानय। अहम् अद्यैव संकल्पं करिष्यामि। अद्य आरभ्य अहं यदा शिखस्य बन्धनं करिष्यामि, यदा भवतः राज्यस्य अहं सर्वनाशं करिष्यामि, तर्हि अहं स्वस्य शिखायाः बन्धनं करिष्यामि। एवं भवान् संकल्पं तु स्वीकर्तुं शक्नोति, परन्तु भवान् किमपि न कर्तुं शक्नोति। भवतः पार्श्वे किं सामर्थ्यम् अस्ति? भवतः पार्श्वे किमपि सामर्थ्यं नास्ति। भवान् केवलम् एकः आचार्य, सामान्य आचार्यः अस्ति। भवतः पार्श्वे कथं सामर्थ्यम् अस्ति? अस्माकं सदृशं मादृशं नृपस्य भवान् कथं विरोधं कर्तुं शक्नोति? भवान् मम पार्श्वे एतादृशः सामर्थ्यम् अस्ति कि अहं
तावत् एतावत् राज्यस्य अनेकाः निर्माणं करिष्यामि, अनेकाः शिक्षकस्य निर्माणं करिष्यामि, अनेकाः विपस्य निर्माणं करिष्यामि। अहम् एकः आचार्यः अस्मि, भवान् न जानाति। अहं जानामि, परन्तु भवतः पार्श्वे कथं सामर्थ्यम् अस्ति? भवान् किं विद्याधारं कृत्वा केवलं भवान् राज्यस्य निर्माणं कर्तुं शक्नोति वा? आम्, भवान् न जानाति, भवतः निर्माणम् एकः गुरुः, एकः आचार्यः कृतवान् आसीत्, तर्हि भवान् तत्रैव आसीत्, उपविष्टाः अस्ति। एतदर्थम् अहं सर्वस्य निर्माणं करिष्यामि, शिक्षकाः, आचार्याः, नृपाः, सर्वे जनस्य। अस्तु, अहमपि भवतः सामर्थ्यं पश्यामि, कदापि भवान् किं कर्तुं शक्नोति। अस्तु। संस्कृतस्य यात्रा कदाचित् साधनस्य अभावे एव आरब्धम्। एतावत् पर्यन्तं लक्षाधिकजनाः संस्कृतं वक्तुं शक्तवन्तः। कथमेतत्? एकं संस्कृताभिमानी यत्र कुत्रापि लब्धः, यथा तथापि लब्धः, ते सर्वे आगतवन्तः, युगपत् रूपेण समायाताः। भारतस्य भाषा का भोजपुरी, हिंदी क्षेत्रस्य भाषा, भोजपुरी बिहार उत्तर प्रदेशस्य भाषा, मणिपुरे मणिपुरी भाषा, उत्कले उत्कल भाषा, असमे असमिया भाषा, दक्षिणे तमिल तेलुगु इत्यादि भाषा, गुजराते गुजराती भाषा, भारतस्य भाषा का, तर्हि भारतस्य एका एव स्वाभाविकी भाषा संस्कृत भाषा। प्रमाणं किम्? अटकतः कटक पर्यंतम, कश्मीरतः कन्याकुमारी पर्यंतम कहीं भी संस्कृत भाषा का विरोध नहीं है। संस्कृतम अवगच्छेयुः न अवगच्छेयुः, संस्कृतम पठेयुः न पठेयुः, किंतु संस्कृत भाषायाः विरोधः समग्र भारते कुत्रापि नास्ति। पुनः एकवारं गीतस्य प्रस्तुतिं पश्यन्ताम्। निरवगुन्तन्मुखं सम्मुखं सागत, निरवगुन्तन्मुखं सम्मुखं सागत, यावनं यौवनेनाविशदघटितं, यावनं यौवनेनाविशदघटितं, दृष्टिर्होदो भवतादृशचावयो, दृष्टिर्होदो भवतादृशचावयो, लोकयित्वारणं तद्महद्रञ्जितं, मम चन्द्रदिशे आदिशं मेलने, यद्वया लोकितं तद्महद्रञ्जितं। कल्पयन्तां परिस्थितिः प्रतिकूला एव आसीत्, तदपि संस्कृतकार्यकर्तारः सर्वकारस्य अनुदानम् अवदानं प्रति न तु आशान्विताः आसन्, न तु ते इष्टवन्तः। संस्कृतेन संभाषणं भवेत्, तदर्थं गंगा शिवस्य जटायां बन्धिता आसीत्। संस्कृतगंगा जटायां, पंडितानां जटायां बन्धिता आसीत्। ततः अनेकव्या इति तपश्चर्याम् आरब्धवन्तः इति कारणेन इदानीं वयं पश्यामः 1 कोटि जनाः संस्कृतेन सम्भाषणं कुर्वन्ति। नगरे, ग्रामे, वनवासी क्षेत्रेषु सर्वत्र, लेह लद्दाख मध्ये अपि कथं घण्टाद्वयं ददातु, 10 दिवसेषु भवान् संस्कृतेन सम्भाषणं कर्तुं शक्नोति। संस्कृतभारती कार्यं ततः आरब्धं। घण्टाद्वयं 10 दिनानि, लक्षाधिकशिबिराणि चालितानि, उपकोटिजनाः संस्कृतेन सम्भाषणं कुर्वन्ति। संस्कृतभारत्याः कार्यस्य प्रथमसोपानं सम्भाषणकर्तॄणां निर्माणम्। इदानीं संस्कृतं मृतभाषा इति कोऽपि वक्तुं न शक्नोति। संस्कृतेन किञ्चित् वा सम्भाषणं करोति, तस्य पठितुम् इच्छा भवति, पठनार्थं पत्राचारमाध्यमेन संस्कृतं, विद्यालय संस्कृत योजना, वर्णमयं चित्रमयं एतादृश पुस्तकानि, विद्यालय संस्कृत योजना वयं कृतवन्तः। 6,000 गृहाणि यत्र गृहजनाः सर्वे संस्कृतेन वदन्ति। सम्भाषणार्थं योजना, सम्भाषणस्य अग्रिमं
पठनार्थं योजना भद्राचार्य माध्यमेन संस्कृतं विद्यालय संस्कृतं पठनार्थं बालकेन्द्राणि बालेभ्यः तदर्थमपि पाठ्यक्रमः डेली ड्यूटीस् प्रतिदिनस्य कर्तव्यानि प्रातः उत्थाय कराग्रे वसते लक्ष्मीः भोजनात् पूर्वम् अन्नपूर्णे सदा पूर्णे सायंकाले दीपज्योति परं ब्रह्म रात्रौ शयनसमये व्हाट्सएप दृष्टन् पश्यन् शयनं न शयनसमये रामं स्कन्दं हनुमन्तं वैनतेयं वृकोदरं शयने यस्मरे नित्यं दुस्वप्नं तस्य नश्यति। हमने दुस्वप्न कभी भी नहीं देखा है। संस्कृतस्य पुनरुज्जीवनं वयं दृष्टवन्तः। हम सरकार के पीछे नहीं गए हैं, सर्वकारस्य अनुदानस्य पृष्ठे वयं न गतवन्तः। संस्कृत भारत्यां there is not even a single paid worker. Everybody is a volunteer. यह कंटकाकीर्ण पथम मापनोति लक्ष्यं प्राप्नोति। संस्कृतस्य यात्रा अपि तथैव प्रचलति। कोऽपि गीतस्य रचनां करोति, कोऽपि सरलस्वरूप व्याकरणं साधयति, कोऽपि शिक्षकान् सिद्धं करोति, कोऽपि स्वनाम वक्तुं संस्कृते इति पाठयति। सर्वे आहत्य आन्दोलनं जातं, संस्कृत आन्दोलनं। वयमपि घटकरूपेण एव। तर्हि इदानीम् एतावदेव। पुनर्मिलामः। नमस्काराः। संसद टीवी के और भी प्रोग्राम्स देखने के लिए सब्सक्राइब करें हमारा YouTube चैनल और हाँ, इन्हें लाइक और शेयर करना ना भूलें।